नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चम्पूकाव्यस्य चतुर्थभागस्य विषये आलोचनां करिष्यामः। एतस्य चम्पूकाव्यस्य चतुर्थभागस्य विषयस्य नाम भवति जीवन्धर चम्पूः हरिश्चन्द्रः। तर्हि आगच्छन्तु विषयारम्भं कुर्मः। जीवन्धर चम्पूः एकं चम्पूकाव्यं भवति। जीवन्धर चम्पूकाव्यस्य रचयिता हरिश्चन्द्रः अस्ति। जीवन्धरः कश्चित् जैनमुनिः भवति। जैनमुनिं जीवन्धरम् आश्रित्य हरिश्चन्द्रः जीवन्धर चम्पूकाव्यम् अरचयत्। जीवन्धर चम्पू ग्रन्थं गुणभद्रः संकलितवान्। गुणभद्रः 907 विक्रमाब्द अभितः जीवन्धर चम्पू ग्रन्थं संकलितवान्। जीवन्धर चम्पू ग्रन्थः उत्तरपुराणस्य उपजीव्यकाव्यं भवति। हरिश्चन्द्रस्य अन्यनाम भट्टार हरिश्चन्द्रः अस्ति। भट्टार हरिश्चन्द्रः जीवन्धर चम्पू ग्रन्थे गद्यकाव्यकारं बाणभट्टम् अस्मरत्। हरिश्चन्द्रः द्वौ कवि अस्मरत्। तौ द्वौ कवि इत्थं भवतः यथा बाणभट्ट माघः च। बाणभट्ट माघयोः भावभासे च हरिश्चन्द्रः अनुसरणम् अकरोत्। जीवन्धर चम्पू ग्रन्थे जीवन्धरः नायकः भवति। जीवन्धर चम्पू ग्रन्थे शान्तरसः अंगीरसः अस्ति। शान्तरसस्य स्थायी भावः निर्वेदः वैराग्यः शमः एते त्रयः च भवन्ति। तर्हि अद्य एतावत् पर्यन्तं चम्पू ग्रन्थस्य चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पञ्चमभागस्य विषये आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।